नमो भगवते वासुदेवाय। अथ सप्तदशोऽध्यायः। श्रीशुक उवाच। तत्र भगवतः साक्षात् यज्ञलिङ्गस्य विष्णोर्विक्रमतो वामपादाङ्गुष्ठनखनिर्भिन्नोर्ध्वाण्ड कटाह विवरेणान्तः प्रविष्टा या बाह्य जलधारा तच्चरणपङ्कजा वने जनारूढकिञ्जलकोपरञ्जिताखिल जगधगमलापहोपस्पर्शनामला साक्षात् भगवत्पदीत्यनुपलक्षित वचोभिधीयमानाति महता कालेन युगसहस्रोपलक्षणेन दिवो मूर्धन्यवततार यत्तद्विष्णुपदमाहुः यत्र वाववीरव्रत औत्तानपादिः परं भागवतोऽस्मत्कुलदेवता चरणारविन्दोदकमिति यामनुसवनमुत्कृष्यमाणे भगवद्भक्तियोगेन दृढं क्लिद्यमानान्तर्हृदय औत्कण्ठ्यविवसामीलितलोचनयुगलकुड्मलविगलिता मलवाष्पकलयाभिव्यज्यमान रोमपुलककुलकोऽधुनापि परमादरेण शिरसा बिभर्ति ततः सप्तऋषयस्तत्प्रभावाभिज्ञा यां ननु तपस आत्यन्तिकी सिद्धिरेतावति भगवती सर्वात्मनि वासुदेवेऽनुपरत भक्तियोगलाभे नैवोपेक्षितान्यार्थात्मगतयो तिमिवागतां मुमुक्षव इव सबहुमानमद्यापि जटाजूटैरुद्वहन्ति ततोऽनेकसहस्रकोटिविमानानीकसङ्कुलदेवयानेनावतरन्तीन्दुमण्डलमावार्य ब्रह्मसदने निपतति तत्र चतुर्धा विद्यमाना चतुर्भिर्नामभिश्चतुर्दशमभिस्पन्दन्ति नदनदीपतिमेवाभिनिवसति सीतालकनन्दा चक्षुर्भद्रेति सीता तु ब्रह्मसदनात् केसराचलादिगिरिशिखिरेभ्यो धोधः प्रस्रवन्ती गन्धमादन्मूर्धसुपतित्वान्तरेण भद्रासु वर्षं प्राच्यां दिशि क्षारसमुद्रमपि प्रविशति एवं माल्यवच्छिखरान्यसुपतन्ते ततोऽनुपरतवेगा केतुमालमभिचक्षुः प्रतीच्यां दिशि सरित्पतिं प्रविशति भद्रा चोत्तरतो मेरुशिरसो निपतिता गिरिशिखिराद् गिरिशिखरमतिहाय शृङ्गवतः शृङ्गादवस्यन्दनमाना उत्तरांस्तु कुरुनभित उदीच्यां दिशि जलधिमभिप्रविशति तथैवालकनन्दा दक्षिणेन ब्रह्मसदनात् बहूनि गिरिकूटान्यतिक्रम्य हेमकूटाद्धैमकूटान्यतिरवसतररहसा लुठयन्ति भारतमभिवर्षं दक्षिणस्यां दिशि जलधिमभिप्रविशति यस्यां स्नानार्थं चागच्छतः पुंसः पदे पदे स्वमेधराजसूयादीनां फलं न दुर्लभमिति अन्ये च नदानद्यश्च वर्षे वर्षे सन्ति बहुशो मेर्वादिगिरिदुहितरः शतशः तत्रापि भारतमेव वर्षं कर्मक्षेत्रमन्यान्यष्टवर्षाणि स्वर्गिणां पुण्यशेषोपभोगस्थानानि भौमानि स्वर्गपदानि व्यपदिशन्ति एषु पुरुषाणामयुतपुरुषायुर्वर्षाणां देवकल्पानां नागायुतप्राणानां वज्रसहनन् बलवयो मोदप्रमुदित महासौरतमिथुन व्यवायापवर्गवर्षधृतैकगर्भकलत्राणां तत्र तु त्रेतायुगसमः कालो वर्तते यत्र ह देवपतयः स्वैः स्वैर्गणनायकैर्विहितमहार्हणाः सर्वर्तुकुसुमस्तवक फलकिसलय श्रिया नम्यमान विटपलता विटपिभिः रूपशुम्भमान रुचिरकाननाश्रमायतनवर्षगिरिद्रोणीषु तथा चामलजलाशयेषु विकच विविध नववनरुहा मोदमुदित राजहंस जलकुक्कुटकारण्डव सारसचक्रवाकादिभिर्मधुकर्णिकराकृतिभिरुपकूजितेषु जलक्रीडादिभिर्विचित्रविनोदैः सुललितसुरसुन्दरीणां कामकलिलविलास हासलीलावलोकाकृष्टमनोद्रष्टयः स्वैरं विहरन्ति नभस्वपि वर्षेषु भगवान् नारायणो महापुरुषः पुरुषाणां तदनुग्रहायात्मतत्त्वव्यूहेनात्मनाद्यापि सन्निधीयते।
इलाव्रते तु भगवान् भव एक एव पुमान् न ह्यन्यस्तत्रापरो निर्विशति भवान्याः शापनिमित्तज्ञो यत्प्रवेक्षतः स्त्रीभावस्तत्पश्चाद् वक्ष्यामि भवानीनाथैः स्त्रीगणार्बुदसहस्रैरवरुध्यमानो भगवतश्चतुर्मूर्तेर्महापुरुषस्य तुरीयां तामसीं मूर्तिं प्रकृतिमात्मनः सङ्कर्षणसंज्ञामात्मसमाधिरूपेण सन्निधाप्यैतदविगृह्णन् भव उपधावति। श्रीभगवानुवाच ॐ नमो भगवते महापुरुषाय सर्वगुणसङ्ख्यानायानन्ताय व्यक्ताय नम इति भजे भजन्यारणपादिपङ्कजं भगस्य कृत्नस्य परम्परायणं भक्तेश्वलं भावितभूतिभावनं भवापहं त्वा भवभावमीश्वरं न यस्य माया गुणचित्तवृत्तिभिर्निरीक्षतो ह्यणवपि दृष्टिरच्यते ईशे यथा नोजतमन्युरहसां कस्तं न मन्येत जिगीषुरात्मनः असदृशो यः प्रतिभाति मायया क्षीवेव मत्वा सवताम्रलोचनः न नागबद्धोर्हण ईशिरे ह्रिया यत्पादयोः स्पर्शनधर्षितेन्द्रियाः यमाहुरस्य स्थितिजन्मसंयमं त्रिभिर्विहीनं यमनन्तुमिरिषयः न वेद सिद्धार्थमिव क्वचित् स्थितं भूमण्डलं मूर्धसहस्रधामसु यस्याद्यासीद् गुणविग्रहो महान् विज्ञानतिश्रियो भगवान् जः किल यस्सम्भवोऽहं त्रिवृता स्वतेजसा वैकारिकं तामसमैन्द्रियं सृजे एते वयं यस्य वसे महात्मनः स्थिताः शकुन्ता इव सूत्रयन्त्रिताः महानहं वैकृततामसेन्द्रियाः सृजामि सर्वे यदनुग्रहादिदं यन्निर्मितां कर्ह्यपि कर्म पर्वणीं मायां जनोऽयं गुणसर्गमोहितः न वेद निस्तारणयोगमञ्जसा तस्मै नमस्ते विलयोदयात्मने। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे सप्तदशोऽध्यायः। श्रीकृष्णार्पणमस्तु।